अस्तु पुनः नमस्ते। तत्र गतसप्ताहे यद् पठितवन्तः वयं तत्र प्रश्नद्वयं पठितवन्तः। तत् पूर्वं पठामि संस्कृतं तत् समापयामः तदपि अस्तु वा? अस्तु तर्हि तत्र राममहोदय प्रथमश्लोकं वदति वा? पठामि संस्कृतं नित्यम्। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। सम्यक् ध्यायामि। तत्र ध्यायामि ध्यायामि न ध्यायामि ध या ध्या ध्यायामि ध्यायामि। तथा अस्तु वा? उत्तमम्। तर्हि द्वितीय श्लोकं नन्दिता। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक् उत्तमं सम्यक्। तत्र तृतीय श्लोकं राजेन्द्र महोदय संस्कृतस्य कृते जीवन्। संस्कृतस्य कृते जीवन् संस्कृतस्य कते यजन् आत्मानामाहतं मन्ये वन्दे संस्कृतमातरम्। तत्र कृते इति भवति। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते कृते यजन् तत्र यजन् अस्तु वा? कृते इति कृते सम्यक् अस्तु। तत्र हरिप्रिये चतुर्थं श्लोकं हिन्दुधर्मं समाजं च तत्र एकक्षणं। सो भवती वदति आत्रेयः अनुवदति। आत्रेय यथा माता वदति तथा अनुसरतु पादशः एकमेकं पादं तथा। हरिप्रिया हिंदू धर्मं समाजं च पवित्रां संस्कृतिं तथा एकक्षणं पादशः पादशः इत्युक्ते किं? हिन्दुधर्मं समाजं च पास् करोतु। सः वदति अनन्तरं द्वितीयपादः पादशः तथा अस्तु वा? पुनः हिंदू एकक्षणं पुनः हिन्दूधर्मः हिन्दु हिन्दुधर्मं समाजं च इति तत्र हिन्दू नास्ति। हिंदू धर्मं समाजं हिंदू हिन्दु हिंदू धर्मं समाजं च हिंदू धर्म समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य ननुकुर्याम विश्वं शान्तिसमन्वितम्। सम्यक् उत्तमं। तत्र गतसप्ताहे अहं न जानामि अस्मिन् वर्गे वा अन्यस्मिन् वर्गे वा तत्र द्वित्राः तत्र सुसुबोध गीतं गीतवन्तः सम्यक् गीतवन्तः अस्मिन् वर्गे वा अन्यत्र वा? इस् इट् इन् दिस् क्लास् or some other class? लास्ट् वीक् तत्र सुसुबोध गीतमासीत् वा? स्मरन्ति वा? No, we आसीत्। didn't do. पूर्वतन सप्ताहे आसीत् वा? Yes. आसीत्। तत्र जनद्वयं तत्र अहम् उक्तवान् एते सम्यक् गायतः इति। Me. प्रिया अनन्तरं ऋचा। अस्तु। तत्र एकः पुरुषः अपि आसीत् राघवेन्द्र। अस्तु अस्तु। न न तु सत्यं तत्र 4-5 जनाः उक्तवन्तः। अहं किम् उक्तवान् अन्ते तत्र केवलं सुसुबोध ताः पङ्क्तयः एव जनद्वयं गायतु इति उक्तवान्। तत्र एका महिला आसीत् एकः पुरुषः आसीत्। तौ कौ
न स्मरामि राघवेन्द्रः एकः Mahodaya, I told also, but I have a sore throat. ओ अस्तु अस्तु चिन्ता मास्तु अस्तु हा राघवेन्द्र महोदय अस्ति वा अस्ति तर्हि केवलं सुसुबोध गायतु पङ्क्तिः सुरससुबोधा विश्वमनोज्ञ ललिता हृद्या रमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। उत्तमं ऋचा वाल्मीकि कवि कोकिल वाल्मीकि विरचिता रामायण रमणीय कथा अतीव सरला मधुर मंजुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। हरिप्रिया अनंत पंक्तिः व्यास विरचिता गणेश लिखिता महाभारते पुण्यकथा कौरव पांडव संकर मथिता नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। नंदिते अनंतर पंक्तिः कुरुक्षेत्र समरांगण गीता विश्ववंदिता भगवद्गीता अमृत मथुरा कर्म दीपिका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। प्रिया भगिनी अनंतर पंक्ति कविकुल गुरु नवरसोन्मेषज ऋतु रघुकुमार कविता विक्रम शाकुन्तल मालविका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना। उत्तमम् एवं गीतं भवति अग्रिम सप्ताहे अन्ये पञ्चजनाः एवमेव अभ्यासं कृत्वा गीतं गायन्तु उत्तमम् तर्हि तद्वारं तत् किं तत् वातायनं किं वातायनं तत् किं तत् पुस्तकं तत् किं किं पुस्तकं सः रामः सः कः सा सीता सा का सीता कः का किं किम् इति प्रश्नः किम् इति प्रश्नः संस्कृतवर्गः अत्र अस्ति संस्कृतवर्गः कुत्र अस्ति गणेशः तत्र अस्ति गणेशस्य चित्रं तत्र अस्ति गणेशस्य चित्रं कुत्र अस्ति द्वारं तत्र अस्ति द्वारं कुत्र अस्ति वातायनं तत्र अस्ति वातायनं कुत्र अस्ति पुस्तकं तत्र अस्ति पुस्तकं कुत्र अस्ति पुनः सत्यं अहम् उक्तवान् आसम् अत्र तत्र इत्युक्ते वी केन् सी इति परन्तु अहं वातायनम् इति अहं वदामि भवन्तः न पश्यन्ति परन्तु यु आर् अस्यूमिङ्ग् दट् देयर इस् अ वातायनं यु आर् एबल् टु सी इति तत्र असम्पशन् तत्र अस्तु वा अन्यथा
अन्यत्र अस्ति इति, अस्तु वा? वाहनम् अन्यत्र अस्ति, वाहनं कुत्र अस्ति? वाहनम् अन्यत्र अस्ति। वाहनम् अन्यत्र अस्ति। देवः सर्वत्र अस्ति, देवः कुत्र अस्ति? देवः सर्वत्र सर्वत्र अस्ति। कुत्र इति प्रश्नः, कुत्र इति प्रश्नः, किम् इति प्रश्नः, कुत्र इति प्रश्नः, कुत्र इति प्रश्नः। संस्कृतवर्गः, संस्कृतवर्गः, संस्कृतवर्गे संस्कृतवर्गे 26 - 1 25 + 1 26 अस्तु। 26 जनाः सन्ति संस्कृतवर्गे, 26 जनाः सन्ति। संस्कृतवर्गे कति जनाः सन्ति? संस्कृतवर्गे 26 जनाः सन्ति। 26 जनाः सन्ति, 26 जनाः सन्ति। संस्कृतवर्गः 1 2 3 4 5 6 7 8 9 10 11 12 13 15 16 17 17 पुरुषाः सन्ति। संस्कृतवर्गे कति पुरुषाः सन्ति? संस्कृतवर्गे पुरुषाः सन्ति। महिलाः 1 2 3 4 5 6 7 8 9 10 11 महिलाः सन्ति, अस्तु वा? संस्कृतवर्गे कति महिलाः सन्ति? संस्कृतवर्गे 11 महिलाः सन्ति। 15 उपनेत्राणि सन्ति, 15 उपनेत्राणि सन्ति। कति उपनेत्राणि सन्ति? 15 15 उपनेत्राणि सन्ति। 15 उपनेत्राणि सन्ति। 15 उपनेत्राणि सन्ति। 15 उपनेत्राणि सन्ति। 3 4 5 6 7 लेखनी। कति लेखन्यः सन्ति? 7 लेखन्यः सन्ति। 7 लेखन्यः सन्ति, अस्तु वा? कति इति प्रश्नः, कति इति प्रश्नः, संख्या तत्र उत्तरं भवति, अस्तु वा? सो किम् इति प्रश्नः, कुत्र इति प्रश्नः, कति इति प्रश्नः, अस्तु वा? पुनः किं, कुत्र, कति, अस्तु वा? अस्तु। संस्कृतवर्गः एकः शिक्षकः अस्ति, एकः शिक्षकः अस्ति। कति शिक्षकाः सन्ति? एकः शिक्षकः अस्ति, एकः शिक्षकः अस्ति, अस्तु वा? एकः शिक्षकः अस्ति। एका घटी अस्ति, एका घटी अस्ति। कति घट्यः सन्ति? एका घटी अस्ति। एका घटी अस्ति, एका घटी अस्ति, एका घटी अस्ति। एकं पुस्तकम् अस्ति, एकं पुस्तकम् अस्ति। कति पुस्तकानि सन्ति? एकं पुस्तकम् अस्ति। एकं पुस्तकम् अस्ति, एकं पुस्तकम् अस्ति। कति पुस्तकानि सन्ति? एकं पुस्तकम् अस्ति। एकः, एका, एकम्। उदाहरणम् आत्रेयः एकः बालकः। कति बालकाः सन्ति? एकः बालकः अस्ति, एकः बालकः अस्ति, एकः बालकः अस्ति, अस्तु वा?
अनेके युवकाः सन्ति। इदानीं वयं केवलम् उमेशः युवकः इति चिन्तयामः। एकः युवकः अस्ति। कति युवकाः सन्ति? एकः युवकः अस्ति। एकः युवकः अस्ति। तथा अनेकाः युवत्यः सन्ति, परन्तु किरण् एका युवती इति चिन्तयामः। कति युवत्यः सन्ति? युवती अपि सम्यक् एव। एका युवती अस्ति। एका युवती अस्ति। एका युवती अस्ति। कल्वाटः क्लेशः नास्ति। कल्वाटः एकः कल्वाटः। कति कल्वाटाः सन्ति? एकः कल्वाटः अस्ति। चषकः। कति चषकाः सन्ति? एकः चषकः अस्ति। एकः चषकः अस्ति। एकः चषकः अस्ति। भावचित्रम्। एकं भावचित्रम् अस्ति। कति भावचित्राणि सन्ति? एकः एकः न, एकं भावचित्रम् अस्ति। एकं भावचित्रम् अस्ति। एकं भावचित्रम्। उपनेत्रपेटिका। उपनेत्रपेटिका। कति पेटिकाः सन्ति? एका उपनेत्रपेटिका अस्ति। चमसः। कति चमसाः सन्ति? एकः चमसः अस्ति। कति छुरिका। कति छुरिकाः सन्ति? एका छुरिका अस्ति। प्रश्नः। एकः प्रश्नः अस्ति राघवेन्द्रस्य एकः प्रश्नः अस्ति। कति प्रश्नाः सन्ति? राघवेन्द्र, कः प्रश्नः? So when do you use asti versus santi? What is the difference? उत्तमः प्रश्नः। एकः शिक्षकः अस्ति। गोविन्दः एकः एव शिक्षकः। एकः शिक्षकः अस्ति। गोविन्दः शिक्षकः, राघवेन्द्रः शिक्षकः, राघवः शिक्षकः, शिवः शिक्षकः, श्रीकान्तः शिक्षकः। शिक्षकः अस्ति। पञ्च शिक्षकाः सन्ति। एकः शिक्षकः अस्ति। अवगतम्? एकः शिक्षकः अस्ति। पञ्च शिक्षकाः सन्ति। अस्तु, पुनः अस्ति, सन्ति। पुरुषः अस्ति, पुरुषाः सन्ति। बालिका। कः अनुवादं करोति तत्र? अरे डिलीट करोतु। आङ्ग्लभाषे अनुवादः पापम्, संस्कृतेन सम्भाषणं पुण्यम्। पुनः यः कृतवान् पुनः मा करोतु, अस्तु वा? पुनः पुरुषः अस्ति, पुरुषाः सन्ति। महिला अस्ति, महिलाः सन्ति। नदी अस्ति, गंगा नदी अस्ति। नद्यः गंगा नदी, यमुना नदी, कृष्णा नदी, गोदावरी नदी, नर्मदा नदी। नद्यः नद्यः सन्ति।
मंदिरम, लिवर्मोर मंदिरम, फ्लशिंग मंदिरम, मीनाक्षी मंदिरम, ह्यूस्टन मीनाक्षी मंदिरम, लेमांट शिकागो समीपे, श्रीराम मंदिरम, पिट्सबर्ग बालाजी मंदिरम, मंदिरम अस्ति, मंदिराणि सन्ति, मंदिराणि सन्ति। अवगतम? मंदिरम अस्ति, मंदिराणि सन्ति। अस्तु वा? हाँ। कति इति प्रश्नः सर्वदा बहुवचने, सर्वदा बहुवचने। उत्तरं बहुवचने भवति अथवा एकवचने भवति। अस्तु वा? अवगतम? हाँ। पंच पुरुषाः सन्ति, पंच महिलाः सन्ति, पंच घट्यः, एका घटी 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 घटी, पंच घट्यः सन्ति, पंच पुस्तकानि सन्ति, पंच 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 पंच, भेदः नास्ति, समानं रूपम्। अस्तु वा? पंच। षड्, षड् पुरुषाः सन्ति, षड् महिलाः सन्ति, षड् पुस्तकानि सन्ति, भेदः नास्ति। सप्त, भेदः नास्ति। नवदश, भेदः नास्ति। विंशतिः, भेदः नास्ति। विंशतिः पुरुषाः सन्ति, विंशतिः महिलाः सन्ति, विंशतिः दूरवाण्यः सन्ति, विंशतिः उपनेत्राणि सन्ति, भेदः नास्ति। हाँ, एकं भेदः अस्ति। एकः पुरुषः अस्ति, एका महिला अस्ति, एकं पुस्तकम् अस्ति। अस्तु वा? इदानीम् अभ्यासः। अभ्यासः कः? किमपि अहं किमपि पृच्छामि, उत्तरम् एकमिति उत्तरं भवतु, परन्तु लिङ्गानुसारम्। अस्तु वा? उदाहरणं, राघवेन्द्र, सन्ति किमपि मा पश्यतु, अत्र पश्यतु। Sorry, disturbance. अस्तु, कति दर्पणाः सन्ति? पंच दर्पणाः सन्ति। एकः दर्पणः अस्ति। एकः दर्पणः अस्ति। अस्ति, हाँ। पञ्च अभवत्, तद् गतसप्ताहस्य पाठः। एकम् इति नूतनः पाठः। अस्तु, अमूल्य महोदय, कति मञ्चाः सन्ति? एकः मञ्चः अस्ति। अस्ति, हाँ। इदानीम् उत्तरम् एकमेव। अस्तु वा? अन्यत् किमपि नास्ति। हाँ, बालाजी, अमूल्य, बालाजी महोदयं पृच्छतु। विद्युद्दीपः। बालाजी महोदय, कति विद्युत् दीपाः सन्ति? एकः विद्युत् दीपः अस्ति। हाँ, सम्यक्। बालाजी, मीरा, करदीपः। बालाजी, कति करदीपः अस्ति, सन्ति। करदीपाः सन्ति। करदीपाः सन्ति। एकं करदीपः सन्ति। मीरा भगिनी, एकः करदीपः अस्ति। एकः करदीपः अस्ति। बालाजी महोदय पुनः, बालाजी, मीरा पुनः सः एव प्रश्नः, तदेव उत्तरं पुनः। बालाजी, कति? एकः करदीपः सन्ति। महोदय, एकक्षणं महोदय, don't look at anything, look at the screen. If you look at anything, then you are going to make it, you don't say properly. Look at the screen, don't look at anything. All of you, listen to my voice, then do it things. If you write down and then repeat, you won't do it properly, okay? Kati iti prashnaः, करदीपः। प्रश्नः सर्वदा बहुवचने भवति। बहुवचनम् इत्युक्ते किं? करदीपः, करदीपाः। कति करदीपाः सन्ति इति प्रश्नः। बालाजी पृच्छतु, कति करदीपाः सन्ति। करदीपाः सन्ति। करदीपाः सन्ति। एकं करदीपः अस्ति।
एकः करदीपः अस्ति। एकः करदीपः अस्ति। पुनः बालाजी मीरा सः एव प्रश्नः तदेव उत्तरं। बालाजी कान्तिकरदीपः अस्ति। करदीपाः सन्ति। करदीपाः सन्ति। एकः करदीपः अस्ति। बालाजी महोदय पुनः एकवारं कति करदीपाः सन्ति। एकः करदीपः सन्ति। करदीपः अस्ति अस्ति। सम्यक् उत्तमम् उत्तमम् उत्तमम्। मीरा देविका मण्डपः इति हिंट वर्ड। कति मण्डपः अस्ति। मण्डपाः सन्ति। कति मण्डपाः सन्ति। एकमण्डपः अस्ति। एकः मण्डपः अस्ति। एकः मण्डपः अस्ति। एकः मण्डपः अस्ति। देविका हरिप्रिया पादत्राणम्। कति पादत्राणानि कति पादत्राणानि सन्ति। एकं पादत्राणम् अस्ति। सम्यक्। हरिप्रिया आत्रेय कङ्कतम्। कति कङ्कतानि सन्ति। एकः कङ्कतः अस्ति। पुनः हरिप्रिया आत्रेय कति कङ्कतानि सन्ति। एकः कङ्कतः अस्ति। एकं कङ्कतं कङ्कतानि वाहनं वाहनानि। आत्रेय किं जातं। CPU your CPU is much better than ours. अस्तु पुनः हरिप्रिया आत्रेय सः एव प्रश्नः तदेव उत्तरं। कति कङ्कतानि सन्ति। एकं कङ्कतम् अस्ति। उत्तम है फै ददातु हरिप्रिया। सम्यक् उत्तमम्। आत्रेय श्रीकान्त हिंट वर्ड भावचित्रम्। कति भावचित्राणि सन्ति। उत्तमम्। श्रीकान्त एकं भावचित्रम् अस्ति। उत्तमम्। सीवनयन्त्रम्। श्रीकान्त शिव कति सीवन्त्राणि सीवनयन्त्राणि कति यन्त्राणि सन्ति। महोदय कटिन कति कति ता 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 ध ध न ता कति कति सीवनयन्त्राणि सन्ति। एकं सीवनयन्त्रः अस्ति। सीवनयन्त्रम् अस्ति। सीवनयन्त्रम् अस्ति। शिव राघव वातायनम्। कति वातायनानि सन्ति। एकं वातायनम् अस्ति। सम्यक् उत्तमम्। राघव किरण जवनिका। कति जवनिकायाः सन्ति। जवनिकाः कति जवनिकाः सन्ति। एका जवनिका अस्ति। उत्तमम् उत्तमम्। यानपेटिका किरण वीणा। कति what was the word? यानपेटिका यानपेटिकाः सन्ति। कति यानपेटिकाः सन्ति। एका यानपेटिका अस्ति। उत्तमम्। वीणा ऋतु निधानिका। कति निधानिका सन्ति। निधानिकाः सन्ति। एका निधानिका अस्ति। ऋतु विनीत महोदय तत्र द्विचक्रिका।
कति द्विचक्रिकाः सन्ति? एका द्विचक्रिका अस्ति। हाँ, विनीत श्याम पांचालिका। कति पाञ्चालिकाः सन्ति? पांचालिकाः सन्ति। कति पाञ्चालिकाः सन्ति? एका पाञ्चालिका सन्ति। अस्ति, एका पांचालिका अस्ति। अस्ति अस्ति एका पाञ्चालिका अस्ति। पुनः विनीत श्याम। कति पाञ्चालिकाः सन्ति? एका पाञ्चालिका अस्ति। हाँ, सम्यक्। श्याम ऋचा मापिका। कति मापिकाः सन्ति? एका मापिका अस्ति। ऋचा नंदिता माला। कति मालाः सन्ति? एका माला अस्ति। सम्यक्। नंदिता प्रिया पुष्पाधानी। कति पुष्पधान्यः सन्ति? पुष्पाधान्यः। पुष्पधान्यः सन्ति। एका पुष्पाधानी अस्ति। उत्तमं। प्रिया कौस्तुभ दूरवाणी। कति दूरवाण्याः सन्ति? दूरवाण्यः। दूरवाण्यः सन्ति। एका दूरवाणी अस्ति। कौस्तुभ आशीष कर्तरी। आशीष महोदय, कति कर्त्र्याः सन्ति? कर्तरी कर्तरीयः वदतु। कर्तरीयः। एका कर्तरीयः सन्ति। एका कर्तर्या अस्ति। कर्तरी अस्ति। कर्तरी अस्ति। पुनः एका कर्तरी अस्ति। पुनः कौस्तुभ आशीष सः एव प्रश्नः तदेव उत्तरम्। कति कर्त्र्याः सन्ति? एका कर्तरी अस्ति। कर्तर्यः अस्तु वा कौस्तुभ? कर्तर्यः। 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 कर्तरी ई गच्छति। कर्तर् कर्तर् खटर तथा कर्तर् यः कर्तर्यः अस्तु वा? कर्तर्यः। कर्तर्यः। कर्तर्यः सन्ति। कति कर्तर्यः सन्ति? कति कर्तर्यः सन्ति? एका कर्तरी अस्ति। उत्तमम्। आशीष राम चषकः। कति चषकाः सन्ति? चषकाः। चषकाः सन्ति। एकः चषकः अस्ति। राम शुभश्री पात्रम्। कति पात्राणि सन्ति? एकः पात्रम् अस्ति। एकं पात्रम् अस्ति। मीरा भगिनी कृपया अनम्यूट करोतु। म्यूट करोतु मीरा भगिनी। म्यूट। प्लीज बी ऑन म्यूट। अस्तु। राम शुभश्री पुनः सः एव प्रश्नः तदेव उत्तरम्। कति पात्राणि सन्ति? सन्ति। एकं पात्रम् अस्ति। सम्यक्। उत्तमं। शुभश्री उमेश। उमेश महोदय, तत्र अग्निपेटिका। कति अग्निपेटिकाः सन्ति? अग्निपेटिकाः। अग्निपेटिकाः सन्ति। एकम् अग्निपेटिका अस्ति। एका अग्निपेटिका एका पेटिका अस्ति। अग्निपेटिका। एका अग्निपेटिका अस्ति। एका पेटिका अस्ति। अस्ति। उत्तमं। शुभश्री उमेश सः एव प्रश्नः तदेव उत्तरम्। कति अग्निपेटिकाः सन्ति? एका अग्निपेटिका अस्ति। सम्यक्। उमेश राजेन्द्र मिश्रकम्। कति
मिश्रकानि सन्ति कति मिश्रकानि सन्ति एकं मिश्रकम् अस्ति सम्यक् उत्तमं राजेन्द्र कल्पना घटः कति घट्यानि सन्ति घटाः कति घटाः सन्ति कल्पना एकः घटः अस्ति उत्तमं सम्यक् कल्पना नवनीता तत्र दर्वी कति दर्व्यः सन्ति पञ्चदर्व्यः सन्ति एका दर्वी अस्ति एका दर्वी अस्ति पुनः कल्पना नवनीता सः एव प्रश्नः तदेव उत्तरम् कति दर्व्यः सन्ति एका दर्वी अस्ति उत्तमम् सो एकमिति तत्र एकमिति उत्तरं तत्र भवति अनन्तरं पुरुषः भवति एकः पुरुषः महिला भवति एका महिला वाहनं भवति एकं वाहनम् अस्तु वा उदाहरणं रामः एकः रामः सीता एका सीता जानकी एका जानकी वाहनम् एकं वाहनम् अस्तु उत्तरं तथा भवति अस्ति इति एकमिति एकवचने अस्ति इति भवति उत्तमं इदानीं तथैव कुर्मः शीघ्रं कुर्मः प्रश्नः सर्वदा बहुवचने कति इति अस्तु वा भवन्तः एव किमपि चिन्तयन्तु तत्र चषकः भवतु चमसः भवतु ग्रामः भवतु देशः भवतु वृक्षः भवतु आसन्दः भवतु देवालयः भवतु ग्रन्थालयः भवतु कार्यालयः भवतु तथा अथवा उत्पीठिका भवतु वार्तापत्रिका भवतु छुरिका भवतु तथा अथवा अंकनी भवतु लेखनी भवतु घटी भवतु नदी भवतु तथा अथवा वाहनं भवतु पुष्पं भवतु पत्रं भवतु उपनेत्रं भवतु पुस्तकं भवतु किमपि भवतु अस्तु वा तथा एकं पदं कति इति बहुवचने प्रश्नः उत्तरम् एकमिति एव भवेत् तथा अस्तु वा तत्र किరణ్ वीणा कोऽपि प्रश्नः किరణ్ I didn't actually understand what you asked. अस्तु वीणा किరణ్ कति सूतयाः सन्ति सूतयाः सन्ति स्यूताः सन्ति स्यूताः सन्ति पंच स्यूताः सन्ति एकमेव एकः स्यूतः अस्ति सम्यक् उत्तमं वीणा किరణ్ सः एव प्रश्नः तदेव उत्तरं पुनः कति सूत्याः सन्ति सूताः कति सूताः स्यूताः कति स्यूताः सन्ति एकः स्यूतः अस्ति उत्तमं किరణ్ राघव किमपि पृच्छतु कति राघव महोदय कति दूरवाण्यः सन्ति उत्तमं राघव एकः दूरवाण्यः अस्ति एका दूरवाणी अस्ति एका दूरवाणी अस्ति पुनः किరణ్ राघव सः एव प्रश्नः तदेव उत्तरं कति दूरवाण्यः सन्ति एका दूरवाणी अस्ति सम्यक् राघव शिव पृच्छतु कति इति प्रश्नः कति कार्यालयाः सन्ति उत्तमं कति कार्यालयाः सन्ति शिव एकः कार्यालयः अस्ति वा उत्तमं सम्यक् शिव विनीत् कति पुष्पाणि
सन्ति। एका पुष्पकम् अस्ति। पुष्पम् अस्ति। एका पुष्पम् अस्ति। एकं पुष्पम् अस्ति। विनीत ऋतु। कति फलानि सन्ति? एकं फलम् अस्ति। ऋतु आशीष। कति द्विचक्रिकाः सन्ति? एका द्विचक्रिका अस्ति। सम्यक्। आशीष कौस्तुभ। कति लेखन्यः सन्ति? लेखन्यः सन्ति। एका लेखनी अस्ति। सम्यक्। कौस्तुभ राजेन्द्र। राजेन्द्र महोदय, कति नासिकाः सन्ति? एक नासिका अस्ति। एका नासिका अस्ति। राजेन्द्र उमेश। कति शाटिकाः सन्ति? एका शाटिका अस्ति। एका शाटिका अस्ति। तो उमेश महोदय, भवान् विवाहितः वा? मैरिड् वा? नास्ति। अस्तु। यदा तद्भवति एका शाटिका इति मा वदतु, 100 शाटिकाः इति वदतु, अस्तु वा? अस्तु। कति इति प्रश्नः, एकम् इति उत्तरं तत्र भवति, तदा एकः, एका अथवा एकम् इति तत्र उदाहरणम्। एकः पुरुषः अस्ति, एका महिला अस्ति, एकं पुस्तकम् अस्ति, तथा उत्तरम्, अस्तु वा? इदानीम् एकम् इति उत्तरं नास्ति, द्वे इति उत्तरं भवति, तदा किं वदामः? प्रश्नः तु तथैव। उदाहरणं, कति पुरुषाः सन्ति? नवनीतः एकः पुरुषः, अमूल्यः एकः पुरुषः। कति पुरुषाः सन्ति इति प्रश्नः। पुरुषद्वयम् अस्ति, द्वयम् इति योजयामः। पुरुषद्वयम् अस्ति। मीरा महोदय, कृपया म्यूट् करोति वा? तत्र शब्दः आगच्छति, कृपया म्यूट् करोतु। तत्र द्वयम् इति भवति, द्वयम् इति तत्र सफिक्स् योजयामः। नवनीतः एकः पुरुषः, अमूल्यः एकः पुरुषः। कति पुरुषाः सन्ति? प्रश्नः बहुवचने। पुरुषद्वयम् अस्ति इति उत्तरम्। पुरुषद्वयम् एकवचने भवति तत्र, यथा आङ्ग्लभाषया ए पेर् आफ् ग्लासेस् तथा एकवचने भवति। पुरुषद्वयम् अस्ति, अस्तु वा? देविका महिला, मीरा महिला। कति महिलाः सन्ति? महिला द्वयम् अस्ति। महिला द्वयम् अस्ति, अस्तु वा? दूरवाणी, अत्र एका दूरवाणी, अत्र अन्या दूरवाणी। कति दूरवाण्यः सन्ति? दूरवाणी द्वयम् अस्ति। दूरवाणी द्वयम् अस्ति। अभ्यासपुस्तकम् एकं पुस्तकम्, अभ्यासदर्शिनी एकं पुस्तकं। कति पुस्तकानि सन्ति? पुस्तकद्वयम् अस्ति। द्वयम् इति योजयामः, सफिक्स् तत्र। पुरुषः पुरुषद्वयम्, महिला महिलाद्वयम्, अंकनी अंकनीद्वयम्, नदी नदीद्वयम्, यमुना नदी गंगा नदी नदीद्वयम् अस्ति। वाहनं BMW वाहनं, मर्सिडीस् वाहनं, वाहनद्वयम् अस्ति। प्रश्नः तु बहुवचने। कति पुस्तकानि सन्ति? पुस्तकद्वयम् अस्ति। कति दूरवाण्यः सन्ति? दूरवाणी द्वयम् अस्ति। कति चषकाः सन्ति? एकः चषकः एकः चषकः। कति चषकाः सन्ति? चषकद्वयम् अस्ति। चषकद्वयम् अस्ति, अस्तु वा? द्वयं द्वयं द्वयं। नन्दिता, प्रश्नः?
one word, Chashakadvayam, one word or two words? सत्यं न एकमेव पदं चषकद्वयम् इति एकमेव पदम् अस्तु वा चषकद्वयं पुरुषद्वयं महिलाद्वयं दूरवाणीद्वयं तथा अस्तु वा उदाहरणं सीतारामः कोदण्डरामः रामद्वयं रामद्वयं एकमेव पदम् अस्तु वा पुनः प्रश्नः बहुवचने उत्तरं द्वयं द्वयम् इति अस्तु वा तर्हि नवनीता भवन्तं पृच्छामि नवनीतः नन्दितां पृच्छति नवनीता कति वातायनानि सन्ति वातायनद्वयम् अस्ति नवनीता नन्दिता कति दूरवाण्यः सन्ति दूरवाणीद्वयम् अस्ति नन्दिता श्रीकान्त कति निधानिका अस्ति निधानिकाः सन्ति कति निधानिकाः सन्ति निधानिका द्वयम् अस्ति सम्यक् श्रीकान्त वीणा कति उपनेत्राणि सन्ति उपनेत्रद्वयम् अस्ति सो श्रीकान्त महोदय तत्र कटि इति एकं पदमस्ति सः भिन्नं पदं तद् कटिः इति भिन्नं पदं तद् अनन्तरं वयं पठामः अत्र कति इति कटि इत्यत्र ट ठ डा ढ न ट टकारः अत्र कति तकारः त थ द ध न कति कति इति प्रश्नः अस्तु वा कटि इत्युक्ते किञ्चित् भिन्नं भवति अर्थः अस्तु वीणा ऋतु महोदय कति नेत्राणि सन्ति नेत्राणि द्वयम् अस्ति न नेत्रद्वयम् अस्ति सम्यक् उत्तमं तद् उत्तमं ऋतु विनीत महोदय कति कुञ्चिकाः सन्ति कुञ्चिकाः द्वयम् अस्ति सम्यक् विनीत शिव महोदय कति द्रोण्यः सन्ति द्रोण्यद्वयम् अस्ति द्रोणीद्वयम् अस्ति द्रोणीद्वयम् अस्ति सो विनीत शिव सः एव प्रश्नः तदेव उत्तरं कति द्रोण्यः सन्ति द्रोणीद्वयम् अस्ति सम्यक् शिव किरण कति लेखन्यः सन्ति लेखनीद्वयम् अस्ति किरण कल्पना लेखनीद्वयम् अस्ति सम्यक् किरण कल्पना कति कुप्यः सन्ति कुप्यः सन्ति कूपी द्वयम् अस्ति कल्पना रघुनाथ कति पुस्तकानि सन्ति पुस्तकद्वयम् अस्ति रघुनाथ राम कति अङ्गुलिकाः सन्ति अङ्गुल्यः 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 अङ्गुलीयकानि सन्ति अङ्गुल्यकं द्वि सन्ति राममहोदय द्वयम् इति सफिक्स् अङ्गुलीयकद्वयम् सर्वे वदन्तु अङ्गुलीयकम् अङ्गुलीयकानि सन्ति कति अङ्गुलीयकानि सन्ति अङ्गुलीयकद्वयम् अस्ति सम्यक् राजेन्द्र कति मापिकाः सन्ति मापिकाद्वयम् अस्ति
अस्तु राघवेन्द्र राजेन्द्र कति स्थलिकाः सन्ति स्थालिकाः स्थलिकाः सन्ति स्थालिका द्वयम् अस्ति सम्यक् राजेन्द्र शुभश्री कति आरक्षकाः सन्ति आरक्षकद्वयम् अस्ति आरक्षकद्वयम् अस्ति शुभश्री प्रिया कति पुस्तकं सन्ति पुस्तकानि ओके कति शिक्षकाः सन्ति शिक्षकाः मास्तु पुस्तकानि कति पुस्तकानि सन्ति पृच्छतु कति पुस्तकानि सन्ति पुस्तकद्वयम् अस्ति शुभश्री प्रिया सः एव प्रश्नः तदेव उत्तरं पुनः कति पुस्तकानि सन्ति पुस्तकद्वयम् अस्ति प्रश्नः सर्वदा बहुवचने अस्तु वा कति पुस्तकानि सन्ति कति पुस्तकानि सन्ति तथा कति दूरवाण्यः सन्ति कति नद्यः सन्ति कति चषकाः सन्ति कति द्वाराणि सन्ति सर्वदा बहुवचने उत्तरं किमपि भवतु अत्र उत्तरं द्वयम् इति योजयामः द्वे इति उत्तरं द्वयम् इति सफिक्स् भवति पुरुषद्वयम् अस्ति महिलाद्वयम् अस्ति नदीद्वयम् अस्ति वाहनद्वयम् अस्ति अस्तु वा प्रिया अनन्तरं मीरा कति अग्निपेटिकाः सन्ति अनम्यूट करोतु मीरा महोदय अनम्यूट करोतु मीरा और वीणा क्षम्यतां मीरा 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 क्षम्यताम् अग्निपेटिका द्वयम् अस्ति मीरा भगिनी हाई फाई सम्यक् उत्तमं सम्यक् सम्यक् उत्तमं सम्यक् मीरा बालाजी कति वेलान्या अस्ति वेल्लन्यः सन्ति कति वेल्लन्या सन्ति वेल्लन्यः सन्ति बालाजी वेल्लन्यः द्वयम् अस्ति वेल्लनी द्वयम् अस्ति वेल्लनी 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 द्वयम् अस्ति तत् किं सा वेल्लनी एका वेल्लनी अस्ति यदा द्वे इति भवति वेल्लनी द्वयम् वेल्लनी अस्ति वेल्लनी अस्ति वेल्लनी वेल्लनी द्वयम् वेल्लनी द्वयम् एका वेल्लनी पर्याप्ता वेल्लनी द्वयं भवति पुरुषाणां कृते इतोपि भीतिः अधिका भवति वेल्लनी जानन्ति वा वेल्लनी महिलानाम् आयुधम् अस्तु बालाजी ईशा कति अङ्कन्याः अस्ति अङ्कन्यः सन्ति कति अङ्कन्याः सन्ति अङ्कन्यः सन्ति आशीष अङ्कन्यः द्वयम् अस्ति अङ्कनी द्वयम् अङ्कनी द्वयम् अस्ति पुनः सः एव प्रश्नः तदेव उत्तरं बालाजी आशीष कति अङ्कन्यः अस्ति अङ्कनी सन्ति एकक्षणं सन्ति अङ्कनी द्वयम् अस्ति सः एव प्रश्नः तदेव उत्तरं पुनः बालाजी आशीष कति अङ्कन्याः सन्ति अङ्कनी द्वयम् अस्ति अङ्कन्यः अङ्कन्याः अस्तु पुनः एकवारं बालाजी आशीष कति अङ्कन्यः सन्ति अङ्कनी द्वयम् अस्ति सम्यक् उत्तमम् आशीष विनीत कति फलानि सन्ति फलं द्वयम् अस्ति फलद्वयम् अस्ति फलद्वयम् अस्ति फलं द्वयं न फलद्वयम् अस्ति विनीत श्याम कति कूप्यः सन्ति कूपी द्वयम् अस्ति
कूपीद्वयम् अस्ति उत्तमं कूपीद्वयम् अस्ति श्याम राघव महोदय कति वाहनानि सन्ति वाहनद्वयम् अस्ति तत्र राघव अमूल्य कति भावचित्राणि सन्ति भावचित्रद्वयम् अस्ति सम्यक् अमूल्य कल्पना कति द्वाराणि सन्ति द्वारद्वयम् अस्ति द्वारद्वयम् अस्ति द्वारद्वयम् अस्ति सम्यक् उत्तमं कति इति प्रश्नः एकमिति उत्तरं भवति तदा तु एकः एका एकमिति तत्र भवति एकः पुरुषः एका महिला एकं पुस्तकं तथा तत्र भेदः अस्ति द्वयमिति भवति तत्र योजयामः द्वयमिति सफिक्स् पुरुषः पुरुषद्वयं महिला महिलाद्वयं नदी नदीद्वयं पुस्तकं पुस्तकं द्वयं न पुस्तकद्वयं तत्र रामः सीता जानकी वाहनं सीता जानकी सुलभं केवलं द्वयमिति योजयामः सीता सीताद्वयं जानकी जानकीद्वयं रामः रामद्वयं रामः द्वयं न रामद्वयं वाहनं वाहनं द्वयं न वाहनद्वयम् अस्तु वा वाहनद्वयं सो रामः रामद्वयं सीता सीताद्वयं जानकी जानकीद्वयं वाहनं वाहनम् अस्तु वा तथैव संख्या त्रीणि भवति तदा त्रयम् इति योजयामः सफिक्स् त्रयं द्वयं त्रयं पुरुषत्रयमस्ति महिलात्रयमस्ति चषकत्रयमस्ति दूरवाणीत्रयमस्ति पुस्तकत्रयमस्ति नदीत्रयमस्ति प्रयागः प्रयागे गंगा नदी प्रवहति यमुना नदी प्रवहति गुप्तगामिनी सरस्वती प्रवहति नदीत्रयम् अस्ति प्रयागे कति नद्यः सन्ति नदीत्रयम् अस्ति नदीत्रयम् अस्ति प्रयागे नदीत्रयम् अस्ति प्रयागे नदीत्रयम् अस्ति नदीत्रयम् अस्ति अस्तु वा तत्र विष्णुः देवः ब्रह्मा ब्रह्मा देवः शिवः देवः कति देवाः सन्ति देवत्रयमस्ति देवाः अनेके देवत्रयमस्ति अस्तु वा देवत्रयमस्ति नवनीतः शिक्षकः शिवः शिक्षकः विनीतः शिक्षकः कति शिक्षकाः सन्ति शिक्षकत्रयमस्ति अस्तु वा हरिप्रिया गायिका हरिप्रिया गायिका प्रिया गायिका नंदिता गायिका कति गायिकाः सन्ति गायिकात्रयम् अस्ति दूरवाणी अस्ति दूरवाणी अस्ति नवनीता दूरवाणी दर्शयतु दूरवाणी अस्ति दूरवाणी अस्ति दूरवाणी अस्ति दूरवाणी अस्ति कति दूरवाण्यः सन्ति दूरवाणी त्रयम् अस्ति पुनः यथा ग्रुप ऑफ 3 एकवचने भवति अस्तु वा पुनः लेखनी अस्ति लेखनी अस्ति लेखनी अस्ति कति लेखन्यः सन्ति
त्रयमस्ति सङ्गणकम् एकमेव सङ्गणकम् एकमेव कति सङ्गणकानि सन्ति सङ्गणकत्रयमस्ति एकं सङ्गणकमस्ति एकमेव सङ्गणकम् संस्कृतवर्गः एकः संस्कृतवर्गः कति संस्कृतवर्गाः सन्ति एकः संस्कृतवर्गः भगवद्गीता एका एव कति भगवद्गीताः सन्ति एका भगवद्गीता अस्ति भगवतः नारायणस्य अवतारः 10 कति अवताराः सन्ति 10 त्रयमिति योजयामः अस्तु वा तथैव चतुष्टयं 4 इति संख्या भवति चतुष्टयमिति योजयामः 2 3 चतुष्टयं वेदाः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः कति वेदाः सन्ति पुनः एकवचने एव वेदचतुष्टयम् अस्ति अस्ति महाभारते दुष्टाः दुःशासनः शकुनिः कर्णः अपरः कः दुर्योधनः दुर्योधनः दुःशासनः कर्णः शकुनिः कति दुष्टाः सन्ति दुष्टचतुष्टयम् अस्ति ब्रह्मः मुखानि मुखं तत्र कति मुखानि सन्ति मुखचतुष्टयम् अस्ति पुनः रामः रामचतुष्टयं सीता चतुष्टयं जानकी चतुष्टयं वाहनचतुष्टयं टोयोटा वाहनं हांडा वाहनं मित्सुबिशी वाहनं सुबरू वाहनं कति वाहनानि सन्ति वाहनचतुष्टयम् अस्ति अस्तु वा पुनः 5 6 7 8 9 10 20 भेदः नास्ति तत्र भेदः नास्ति 5 पुरुषाः सन्ति 5 महिलाः सन्ति 5 नद्यः सन्ति 5 वाहनानि सन्ति यदा एकमिति भवति भेदः अस्ति एकः पुरुषः अस्ति एका महिला अस्ति एका नदी अस्ति एकं वाहनम् अस्ति यदा संख्या 2 इति भवति अथवा 3 इति भवति अथवा 4 इति भवति वयं किं कुर्मः 2 3 चतुष्टयम् अस्तु वा अस्मिन् सप्ताहे भवन्तः किं कुर्वन्तु तत्र पुनः 1.3 and 4.1 so those 2 pages page 1.3 and 4.1 they are like kind of a boon in disguise type of pages for everything you can use those 2 pages udaharanam kati darpanani क्षम्यतां दर्पणानि अहमेव दोषं कृतवान् दर्पणः दर्पणाः कति दर्पणाः सन्ति इति प्रश्नः दर्पणद्वयम् अस्ति इति उत्तरम् अथवा दर्पणत्रयम् अस्ति इति उत्तरम् अथवा दर्पणचतुष्टयम् अस्ति इति उत्तरम् अथवा एकः एव प्रश्नः परन्तु भवन्तः उत्तरं तत्र एवं कुर्वन्तु एकः दर्पणः अस्ति दर्पणद्वयम् अस्ति दर्पणत्रयम् अस्ति दर्पणचतुष्टयम् अस्ति अस्तु वा आहत्य 5 वाक्यानि एकं वाक्यं प्रश्नवाक्यं प्रश्नः भवति कति दर्पणाः सन्ति उत्तरं
एकः दर्पणः अस्ति न न न न दर्पणद्वयम् अस्ति न न न न दर्पणत्रयम् अस्ति न न न दर्पणचतुष्टयम् अस्ति तो एवमेव कुर्वन्तु अहं यथा कृतवान् तथैव ड्रामेटिकलि उदाहरणं कति मञ्चाः सन्ति एकः मञ्चः अस्ति न न न न न मञ्चद्वयम् अस्ति न न न न न मञ्चत्रयम् अस्ति न न न न मञ्चचतुष्टयम् अस्ति अवगतम् आं महोदय तथैव ड्रामेटिक् कुर्वन्तु तदा उदाहरणं गृहे उदाहरणं पत्नी अत्र उदाहरणं पठति भवती करोति पति किं जातं चिन्तयतु अथवा पति करोति पत्नी चिन्तयति पत्नी करोति पति तथा चिन्तयति अस्तु वा अस्तु यू नीड् टु add some flavor to exercise नो चेत् गृहपाठः बोरिङ्ग् अस्तु वा right Atreya you want boring or you want it fun homework interesting add okay so you can do so many things right so you can be jumping up and down and then you can do it जानति वा jumping up and down कथं करणीयमिति न जानति वा कथं करणीयम् एवं तत्र कति दर्पणाः सन्ति एकः दर्पणः अस्ति न न न न दर्पणद्वयम् अस्ति न न न न दर्पणत्रयम् अस्ति तथा किमपि एक्टिङ्ग् कृत्वा करणीयम् अस्तु वा अग्रे सरामः कति इति प्रश्नः अस्तु वा पुनः कुत्र इति प्रश्नः गोविन्दः गृहे अस्ति गोविन्दः कुत्र अस्ति गृहे अस्ति नवनीतः कार्यालये अस्ति नवनीतः कुत्र अस्ति कार्यालये अस्ति नवदेहली भारते अस्ति भारतं भारते नवदेहली कुत्र अस्ति नवदेहली भारते अस्ति फ्रांस देशः नन्दिते पेरिस् नगरं कुत्र अस्ति पेरिस् नगरं फ्रांस् देशे अस्ति नन्दिता रघुनाथ किमपि पृच्छतु कुत्र अस्ति पुस्तकं कुत्र अस्ति पुस्तकं कुत्र अस्ति पुस्तकं अत्र अस्ति तत्र अस्ति मास्तु पुस्तकम् उत्पीठिकायाम् अस्ति रघुनाथ कल्पना कुत्र इति प्रश्नः किमपि वाहनं कुत्र अस्ति कल्पना वाहनं कार्यालये अस्ति वाहनं कार्यालये अस्ति कल्पना किरण दर्पणं कुत्र अस्ति दर्पणः कुत्र अस्ति दर्पणः गृहे अस्ति सम्यक् उत्तमं किरण शिव महोदय जलं कुत्र अस्ति जलं नद्ये अस्ति नद्याम् अस्ति शिव श्याम श्याम महोदय दूरवाणी कुत्र अस्ति दूरवाणी उत्पीठिकायाम् अस्ति दूरवाणी उत्पीठिकायाम् अस्ति ऐफोन दूरवाणी ऐफोन आपणे अस्ति अस्तु श्याम प्रिया प्रिया भगिनी लेखनी कुत्र अस्ति लेखनी हस्ते अस्ति इदानीं केवलम् अस्ति मास्तु अन्यत् किमपि उदाहरणं बालकः पठति बालकः कुत्र पठति बालकः गृहे पठति विद्यालयः विद्यालये गृहं गृहे शाला
शाले शालायां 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 अस्तु अद्य तत्र आसीत् किल आडियो तत्र श्रुतवन्तः वा भवन्तः तत्र किम् आसीत् अहं प्रेषितवान् तत्र तत्र एकवारं पुनः शृणुमः तत्र अस्तु नमस्ते कुत्र इति प्रश्नः प्रश्नस्य अनन्तरं तथा योग्यम् उत्तरं वदतु पुस्तकानि कुत्र भवन्ति पुस्तकानि ग्रन्थालये भवन्ति आपणः आपणे भवन्ति अपि सम्यक् एव यत्किमपि भवतु तत्र तत्र ग्रन्थालये भवन्तु इति अपेक्षितम् उत्तरं परन्तु तत् समानम् उत्तरं भवति चिन्ता नास्ति आपणः आपणे अथवा उत्पीठिकायां पुस्तकानि उत्पीठिकायां सन्ति चिन्ता नास्ति अथवा कपाटिका भवतां शेल्फ् बुक् शेल्फ् भवति कपाटिका पुस्तकानि कुत्र सन्ति कपाटिकायां सन्ति तदपि सम्यक् एव अस्तु वा तत्र किं भवति रामः रामे सीता सीतायां जानकी जानक्यां वाहनं वाहने चषकः चषके वार्तापत्रिका वार्तापत्रिकायां घटी घट्यां सूची अस्ति सूची कुत्र अस्ति घट्याम् अस्ति पुस्तकम् अभ्यासः कुत्र अस्ति अभ्यासः अभ्यासपुस्तके अस्ति पुस्तकं पुस्तके उपनेत्रं मुखम् उपनेत्रं कुत्र अस्ति उपनेत्रं मुखे अस्ति आसन्दः गोविन्दः कुत्र अस्ति गोविन्दः आसन्दे अस्ति मशी लेखनी मशी कुत्र अस्ति लेखन्याम् अस्ति तत्र तीक्ष्णत्वं कर्तरी तीक्ष्णत्वं कुत्र अस्ति कर्तर्याम् अस्ति राधायाः प्रीतिः कृष्णः राधायाः प्रीतिः कुत्र अस्ति कृष्णे अस्ति कौसल्या रामः कौसल्यायाः प्रीतिः कुत्र अस्ति रामे अस्ति मातृवात्सल्यं सीता लवः सीतायाः मातृवात्सल्यं कुत्र अस्ति मातृवात्सल्यं लवे लवः लवे कुशः कुशः महाराष्ट्रं मुम्बै नगरं कुत्र अस्ति महाराष्ट्रे अस्ति बेंगळूरु नगरं कर्णाटकं बेंगळूरु नगरं कुत्र अस्ति कर्णाटके यदा वयं कन्नडभाषायां लिखामः आङ्ग्लभाषायां वदामः कर्णाटक न इति वदामः परन्तु संस्कृतेन वदामः कर्णाटकम् इति वदामः अस्तु वा कर्णाटके अस्ति अस्तु वा कुत्र इति प्रश्नः अस्मिन् सप्ताहे भवन्तः पुनः अभ्यासं कुर्वन्तु अहं
तत्र लिखितवान् किल दर्पणः दर्पणे दर्पणे किम् अस्ति दर्पणे किमपि अस्ति we don't know what it is but something is there तथा अस्तु वा so because we do not know how to say what exactly is there in each of those different items right so tadarthameva kimapi kimapi nama something is there तथा अस्तु वा राघवेन्द्र प्रश्नः कः I googled kimapi and it said it can have many meanings. So you want Google or you want Govinda? I mean, I wanted to understand. Right now. You were using kimapi a lot of times in different scenarios, so I wanted to understand what that is and how. Don't go to Google. Kimapi means something, right? That's it. At this level, something. That's it. Forget Google now. So I'm telling you, you're all preschoolers now, right? I know the preschoolers these days have an iPhone with them and will be doing a lot of things and they can do much better things than us. I understand that. But we're talking about preschoolers of 70s and 80s. That's when we were all preschoolers, right? Many of you, depending upon your age, you were all preschoolers in 70s, 80s, 90s, you know, something like that. So you go back to that time. That time, no iPhone. Tatha. Astu va? So kimapi means something. Iti. Astu va? Agre saramaha. उत्तमः प्रश्नः राघवेन्द्र तर्हि तत्र एका कथा शीघ्रं वदामि एकः काकः अस्ति काकः काकः अस्ति तत्र ग्रीष्मकालः काकस्य पिपासा जलं नास्ति काकः किं करोति काकः अत्र पश्यति जलं नास्ति तत्र पश्यति जलं नास्ति काकः सर्वत्र पश्यति जलं नास्ति कुत्रापि जलं नास्ति किमपि जलं नास्ति कुत्रापि जलं नास्ति तत्र जलं नास्ति जलं नास्ति अत्र जलं नास्ति सर्वत्र पश्यति कुत्रापि जलं नास्ति काकस्य पिपासा सूर्यतापः घर्मः काकः अन्यत्र गच्छति पुनः पश्यति अत्र पश्यति जलं नास्ति तत्र पश्यति जलं नास्ति सर्वत्र पश्यति जलं नास्ति काकः पुनः किञ्चित् दूरं गच्छति तत्र एकां कूपीं पश्यति चषकः कूपी इति चिन्तयतु कूपीं पश्यति कूप्यां जलमस्ति किञ्चिदेव जलमस्ति घटे किञ्चिदेव जलमस्ति किञ्चिदेव जलं काकः पातुं न शक्नोति किं करोमि काकः चिन्तयति किं करोमि एकः उपायः काकः किं करोति काकः किञ्चित् अन्यत्र गच्छति एकं शिलाखण्डम् आनयति कूपे स्थापयति पुनः गच्छति पुनः एकं शिलाखण्डम् आनयति कूप्यां स्थापयति पुनः गच्छति पुनः एकं शिलाखण्डम् आनयति कूप्यां स्थापयति पुनः गच्छति पुनः शिलाखण्डम् आनयति कूप्यां स्थापयति जलम् उपरि आगच्छति काकः जलं पिबति सन्तुष्टः भवति काकः अन्यत्र गच्छति इति काकस्य कथा काकस्य पिपासा अस्तु इदानीं मङ्गलसूत्रं समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः प्रश्नाः सन्ति वा क्वेश्चन्स् प्रिया भगिनी I have a question not about today's class, but about how to tell the time on certain things, especially something like 12:39, 12:37, those kind of things, how to tell that. For that, all you have to know is you got a 12-page handout with you? Yes.
there's a particular page where 1 to 100 is there. Go to that page. I think page 10 or 11 maybe. Yes. 10. Okay. Okay. Go to 37. What does it say? 37 सप्तत्रिंशत्. तावदेव. सप्तत्रिंशत् अधिक सप्तवादनम्. सप्तत्रिंशत् अधिक नववादनं तावदेव. So take the time. Adhika iti yojayetu. Antaram whatever the time after tad yojayetu तावदेव. अस्तु? Okay. उदाहरणं भवती वदतु. इदानीं समयः कः? भवती कुत्र अस्ति? भवती कुत्र अस्ति? किं नगरं? नगरस्य नाम किं? Texas. टेक्सस् मध्ये नगरं किं? Dallas. डालस् नगरं. डालस् नगरे कः समयः? Dallas नगरे 9:32. So 32 अधिक नववादनम्. Okay. So we have to say the 32 first and then Navavadanam, right? सत्यं तदेव किल वयं कुर्मः. समयः कः? सपाद नववादनं, सार्ध नववादनं. प्रथमं तु तद् वदामः, अनन्तरं नववादनं वदामः. तथैव 5 अधिक नववादनं, 10 अधिक नववादनं तथा. कौस्तुभ? भवती क्रिया अर्थ किम्? भवति इति भवति अस्ति समान. अन्य प्रश्नः? अस्तु तर्हि प्रश्नाः सन्ति चेत् अनन्तरमपि वाट्साप् द्वारा भवन्तः पृच्छन्तु, परन्तु अभ्यासं कुर्वन्तु आवश्यकम्. अस्तु वा? मिलामः. विनीत महोदय. धन्यवादः. A quick question on this 4.3a. लतायां पुष्पं विकसति. लतायां पुष्पं विकसति. So plural becomes लतायां पुष्पाणि विकसति, right? विकसन्ति. पुष्पाणि पुष्पं विकसति, पुष्पाणि विकसन्ति. Right. And then in the same, the last one, Vanaram phalam khadati. So Vanaram phalam khadanti. कुत्र पश्यति महोदय? Same 4.3a. वानरः फलं खादति, वानराः फलं खादन्ति. फलं खादन्ति. Yeah, so my question is, why does pushpam becomes pushpani and phalam stays as is? भवान् अस्तु उत्तमं. तत्र किमस्ति? विकसति. किं विकसति? पुष्पं विकसति. अस्तु वा? पुष्पं विकसति. विकसन्ति. कानि विकसन्ति? पुष्पाणि विकसन्ति. तत्र पुष्पं विकसति तत्र. अस्तु वा? अत्र किमस्ति? वानरः खादति. तदर्थमेव तत्र किमस्ति? भवान् पश्यति तत्र 4.3a मध्ये तत्र अंडरलाइन अस्ति किल? तत्र एव परिवर्तनं भवति. यत्र अंडरलाइन अस्ति. Underline, I understood. Underline is to be changed. But why does phalam doesn't change? Tatra for that we need to go to the next level. Tatra vanarah phalam khadati. Pratham khadati. Kaha khadati? Phalam khadati. No. Kaha khadati? Vanarah khadati. अनन्तरमेव वानरः किं खादति इति प्रश्नः आगच्छति. वानरः फलं खादति इति भवति. द्वितीयः प्रश्नः. अत्र किमस्ति? विकसति. किं विकसति? पुष्पं विकसति. तत्र पुष्पमिति तत्र नपुंसकलिङ्गे अस्ति. वानरः इति पुल्लिङ्गे भवति. तदर्थमेव कः खादति? वानरः खादति. किं विकसति? पुष्पं विकसति इति वदामः. अनन्तरं तावदेव. अत्र किं भवति? वानरः फलं खादति. वानरः किं खादति? द्वितीयः प्रश्नः तत्. अस्तु वा? सो तत्र विकसति अनन्तरं खादति. तत्र प्रथमप्रश्नस्य उत्तरं यद् भवति तत्र एव
एकवचनस्य बहुवचनस्य परिवर्तनं करणीयम्। उदाहरणं वानरः खादति। कः खादति? वानरः खादति एकवचने। वानराः खादन्ति इति बहुवचने। पुनः विकसति। किं विकसति? पुष्पं विकसति। पुष्पाणि विकसन्ति। पुष्पाणि विकसन्ति। अस्तु वा? तद् वयम् अनन्तरं पठामः। तत्र परन्तु भवतः किं वदामः, प्रश्नः तु सम्यक् अस्ति। राघवेन्द्र, भवतः प्रश्नः अपि सम्यक् अस्ति। गूगल् मध्ये किमपि तत्र भिन्न अर्थाः भवन्ति इति तदेव। तत्र किं भवति, यदि अहं तत्र इदानीं विनीत् महोदय यत् पृष्टवान्, भवान् यत् पृष्टवान् किमपि इति, तत्र उत्तरं यदा ददामि तदा किं भवति, तद् अन्यत्र गच्छति। इत्युक्ते किञ्चित् नेक्स्ट् लेवल् भवति। तेन तत्र अस्माकम् उद्देशः कः अत्र तत्र 1.3 and 4.1 तत्र तु दर्पणः। तत्र यथा रामः रामे इति भवति, दर्पणः दर्पणे इति तत्र रूपं भवति। दर्पणे किम् अस्ति? We do not know exactly what to say. प्रतिबिम्बः, प्रतिबिम्बम् इति वदामः। तत्र इमेज्। दर्पणे किम् अस्ति? दर्पणे प्रतिबिम्बम् अस्ति, परन्तु we do not know what प्रतिबिम्बम् इत्युक्ते we haven't learned that particular word. तदर्थमेव किमपि something इति इदानीं अस्तु वा? One more question. 5.1. It's the last one, right? Kutram mandiram asti, Kasham mandiram asti, Ujjainiyam mandiram asti, right? And then Puriyam Jagannatha mandiram asti. So Puri is Puriyam or Puriyam? Like sometimes it is half or is it full? Puriyam. Half row, right? Of course. Satyam. Akarah nasti. Purayam nasti. Puriyam. Rakarah, yakarah. Yam. Okay. Thank you. Astu va? Samek. Uttamam. I want questions like this. Raghavendra's question api samek asti. But I mean, just then I wanted to cut him off because it will lead to another discussion. That's why I said just believe in Govinda. That was just a off the cuff answer, but uttama prashna bhavatah api. Astu va? Uttamam. Bring questions. Astu va? Pathantu. Tada eva prashnaः bhavanti. Na pathanti prashnaः na bhavanti. Astu. Milamah. Shubharatri. शुभरात्रि। शुभरात्रि।